परमेश्वराय नमः। ओम आप्यायस्व समेतु ते विश्वतत्सोमवृष्णियं भवावाजस्य संगते क्षीरेण स्नापयामि दधिः क्राव्णो अखारिशं विष्णोरस्य वाजिनः सुरभिनो मुखात्करप्रण आयोगुं शीतारिषतो दद्ना स्नापयामि शुक्रमसि ज्योतिरसि तेजोरसि देवो वत्सवितोत्पना। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वामृगमिव वन्दनान् वृक्षोर्मुक्षीयमामृतात्। परमेश्वराय नमः। भस्मोदकेन स्नापयामि। ओं औं वं जुं सः पूर्ववत्सवः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वावृकमिव वन्दनान् वृक्षोर्मुक्षीयमामृतात्। भस्मोदकेन ॐ गन्धद्वारां द्रादर्शां नित्यपुष्टान् करीषिणी ईश्वरी किं सर्वभूतानां त्वामि औपह्वये श्रियं गन्धोदकेन स्नापयामि। ॐ हरिद्रापीठसंयुक्तसर्वाभरणभूषितां सर्वालङ्कारमुच्चाहि देवत्वं प्रतिगृह्यतां। परमेश्वराय नमः। हरिद्रोदकेन स्नापयामि। ओं काण्डात् परोहन्ति परुजः परि एवानो दूर्वे प्रतनुसहस्रेण शतेन च कुङ्कुमोदकेन स्नापयामि। स्नानानि समर्पयामि परमानन्दबोधाभ्यो निमग्ननिजमुहूर्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि।